शिक्षाशास्त्री द्वितीयवर्षस्य पञ्चमपत्रस्य बवर्गस्य विषयः वर्तते मानवाधिकारशिक्षा। एतस्य व्याख्यानशृङ्खलायाः चतुर्थपरिचर्चायाम् अहं भवतां सर्वेषां स्वागतं व्याहरामि। अद्य अस्माभिः मानवाधिकाराणां महत्त्वस्य विषये परिचर्चा विधास्यते। इतः पूर्वं वयं मानवाधिकाराणां सम्प्रत्ययानां विषये, मानवाधिकारस्य अर्थस्य विषये, मानवाधिकाराणां परिभाषाणां विषये, पुनः मानवाधिकाराणाम् आवश्यकतायाः विषये बहुधा चर्चा विहिता। अद्य अस्माभिः मानवाधिकाराणां महत्त्वस्य विषये परिचर्चा विधास्यते। महत्त्वम् इत्युक्ते कदाचित् एते मानवाधिकाराः न भवेयुः चेत् मानवेभ्यः किं न प्राप्येत, अर्थात् मानवेभ्यः कीदृशी हानिः भवेत्। यदि एते मानवाधिकाराः सन्ति तदा एव मानवेभ्यः तादृशाः सर्वेपि सन्दर्भाः सम्प्राप्ताः सन्ति येभ्यः मानवतायाः संरक्षणं भवति। पुनः मानवीयता सर्वेषु विद्यमाना वर्तते। सर्वेषु इत्युक्ते द्विधा वर्गः समाजे वसति। यद्यपि जनतान्त्रिकी प्रणाली वर्तते, जनतान्त्रिकप्रणाल्यां जनता एव शासकत्वेन वर्तते। एषा जनता एव पुनः शासकानां चयनमपि करोति, पुनः विधानमपि निर्माति। तथापि समाजस्य व्यावहारिकं स्वरूपं यद् पश्यामः तद् अस्माभिः अवलोक्यते यत् शासनात्मिका एका प्रणाली वर्तते, पुनः एकः वर्गः शासकः वर्तते अद्यत्वे अपि, अपरः शासितः वर्गः। अथवा इत्थं वक्तुं शक्यते केचन नियमस्य निर्धारकाः सन्ति, तेषां नियमानाम् अनुपालने रताः ये सन्ति ते एव शासकत्वेन समाजे व्यवहरन्ति अथवा आत्मनः स्थितिं प्रदर्शयन्ति। वयमपि स्वीकुर्मः यत् ते शासकाः, वयं च शासिताः। विविध सर्वकारीयक्षेत्रेषु, कार्यालयेषु, सर्वकारीय अनुष्ठानेषु वयं पश्यामः यत् द्विधा प्रायशः व्यवहारः भवति। एकत्र ते शासकत्वेन अस्मान् निर्दिशन्ति, वयं च शासिताः सन् तेषां निर्देशस्य अनुपालनं कुर्मः। एकत्र तु एकस्मिन् पक्षे तु एषा प्रक्रिया उत्तमा प्रतिभाति, यतोहि कार्यस्य सञ्चालनार्थं सर्वेपि नियन्तारः न भवितुमर्हन्ति। अतः एव केचन नियमस्य नियन्तारः, केचन च तस्य अनुपालकाः भवेयुः चेत् व्यवस्था सम्यक्तया चलेत्। किन्तु तद् विपरीतं यदि पश्यामः चेत् कदाचित् एते शासकाः मानवाधिकाराणाम् उल्लङ्घनमपि कुर्वन्ति। तथापि एतेषां मस्तिष्के सर्वदा एतादृशी धारणा, एषा वार्ता विद्यमाना भवति यत् मानवाधिकाराः सन्ति, तथा च मानवाधिकाराणां तादृशं महत्त्वमपि वर्तते यत् वयम् एतैः जनैः सह कदापि शासकत्वेन व्यवहारं न कर्तुं शक्नुमः, अपि तु वयं सेवकाः स्मः, सेवकत्वेन व्यवहारः करणीयः। तर्हि मानवाधिकाराणां महत्त्वमेव विज्ञापयति एतान् शासकान् यत् एते न केवलं शासकाः अपि तु मानवानां, पुनः ये जनतन्त्रात्मक प्रणाल्यां कार्यरताः सर्वेपि जनाः वस्तुतः सेवकाः एव सन्ति, न तु शासकाः। तर्हि मानवाधिकाराणां महत्त्वं किम्, इतोपि तद्विषये अधुना अस्माभिः परिचर्चा करिष्यते। बान्धवाः, मानवाधिकाराः वस्तुतः सर्वेभ्यः मानवेभ्यः सम्प्राप्ताः तादृशाः अनौपचारिक मौलिकाधिकाराः सन्ति, ये सर्वेषु अपि सामाजिकसन्दर्भेषु मानवव्यवहारस्य अस्मितायाः संरक्षणं कुर्वन्ति। मानवाधिकारेभ्यः
सर्वेभ्यः अधोलिखिताः अधिकाराः मिलन्ति। मानवाधिकारेभ्यः अर्थात ये मानवाधिकाराः निर्धारिताः सन्ति तेभ्यः मानवाधिकारेभ्यः सर्वेभ्यः अपि जनेभ्यः मानवेभ्यः अधोलिखिताः अधिकाराः मिलन्ति। अर्थात कदाचित् एते मानवाधिकाराः न भवेयुः चेत् मानवानां परिस्थितिः कदाचित् विपरीता एव भवेत्। तर्हि प्रथमः अधिकारः वर्तते जीवनं जीवितुम् अधिकारः इति वक्तुं शक्यते। जीवनस्य अधिकारः मानवाधिकारः सर्वेभ्यः यस्यां कस्यामपि परिस्थितौ जीवनं जीवितुम् अधिकारं प्रददाति। अर्थात वयं यथा तथा अपि जीवनस्य अस्माकं संरक्षणं भवेत्। अस्माकं ये सेवकाः सन्ति अथवा तथा कथिताः ये सर्वकारीय सदस्याः सन्ति तेषामपि दायित्वं वर्तते यत् समेषामपि मानवानां जीवनस्य संरक्षणं यथा भवेत् तथा तैः आचरणं करणीयं, तथा तैः व्यवहारः करणीयः। यदि मानवाधिकाराः न भवेयुः चेत् कदाचित् एकस्य यः निर्धनः वर्तते तस्य पार्श्वे धनं न भवेत् चेत् चिकित्सकाः अथवा चिकित्सालयाः तेषां जीवनस्य संरक्षणमपि न कुर्युः। अत एव मानवाधिकाराः तेभ्यः अधिकारं प्रददाति यत् सर्वकारीय चिकित्सालयेषु सर्वकारीयेभ्यः चिकित्सकेभ्यः ते चिकित्सां कारयितुं शक्नुवन्ति, स्वस्य जीवनस्य रक्षणं कर्तुं शक्नुवन्ति। यदि एते मानवाधिकाराः न भवेयुः चेत् कदाचित् तेषां जीवनस्य रक्षणं न भवेत्। अतः मानवाधिकाराणाम् अत्यन्तं महत्त्वं वर्तते। पुनः द्वितीयः पक्षः वर्तते निष्पक्षपरीक्षणस्य अधिकारः। एकः जनः यदि अन्यैः सम्पादितेन व्यवहारेण सन्तुष्टः न वर्तते चेत् सर्वेभ्यः मानवेभ्यः निष्पक्षपरीक्षणस्य अधिकारः प्राप्तः वर्तते। वयं आपणेभ्यः किमपि वस्तु क्रीत्वा आनीमः, तद्वस्तु यदि सम्यक् नास्ति, गुणवत्तायुक्तं नास्ति, अस्माभिः परीक्षणं कृत्वा यदि तद्द्रक्ष्यते, वयं परीक्षणं कृत्वा यदि पश्यामः यदि तस्य मेलापनं न भवति सम्यक्, इत्युक्ते तद् गुणवत्तायुक्तं नास्ति चेत् तस्य प्रदातुः पुनः निर्मातुः कृते वयं गत्वा परीक्षणस्य निमित्तं वक्तुं शक्नुमः, भो परीक्षणं कृत्वा दर्शयतु, भवताम् एतद् वस्तु यद् वर्तते तद् गुणवत्तायुक्तं नास्ति। यदि सः न स्वीकरोति चेत् न्यायालये गत्वा अपि अस्माकम् अधिकारः वर्तते, उपभोक्तॄणाम् अधिकारः वर्तते यत् ते निष्पक्षपरीक्षणस्य कृते न्यायालये वक्तुं शक्नुवन्ति। पुनः न्यायालयः एव तेभ्यः निर्मातृभ्यः निर्देशान् ददाति यत् भवन्तः परीक्षणं कृत्वा ज्ञापयन्तु। यदि समस्या आगच्छति चेत् उपभोक्ता तस्य कृते पुनः सः धनमपि स्वीकरोति, पुनः तस्य उपरि समस्याः अपि आगच्छन्ति निर्मातुः उपरि, पुनः विक्रेतुः उपरि। तर्हि निष्पक्षपरीक्षणस्य अधिकारः सर्वेभ्यः अपि सम्प्राप्तः वर्तते। पुनः तृतीयः पक्षः वर्तते अभिव्यक्तेः स्वतन्त्रतायाः अधिकारः। वस्तुतः मौलिकाधिकारेषु अयम् अधिकारः अनुस्यूतः वर्तते, तथापि मानवाधिकाराणां महत्त्वम् अत्यन्तम् उत्कृष्टपरिस्थितौ नयति अयम् अधिकारः। अभिव्यक्तेः स्वतन्त्रतायाः अधिकारः एव अस्माकं मनसि विचारे अथवा मस्तिष्के यत् किमपि चलति तद् वयम् उक्त्वा सर्वान् ज्ञापयितुं शक्नुमः, नो चेत् कदाचित् मानसिकरूपेण रुग्णाः एव भविष्यामः। अत एव अभिव्यक्तेः आधारेण अस्माकं मनः यदि सन्तुष्टः नास्ति कस्यापि कार्येण, कस्यापि व्यवहारेण, कस्यापि नियमेन चेत् वयम् उक्त्वा ज्ञापयितुं शक्नुमः। अभिव्यक्तेः स्वतन्त्रता सर्वेभ्यः सम्प्राप्तं वर्तते। अतः मानवाधिकाराणां महत्त्वविषये अभिव्यक्तेः स्वतन्त्रता स्वकीयं विशिष्टं स्थानं रक्षति।
पुनः अग्रिमः पक्षः वर्तते धर्मानुचरणस्य अधिकारः। धर्मानुचरणः इत्युक्ते अ, वस्तुतः भारतसन्दर्भे पश्यामः चेत् पन्थनिरपेक्षराष्ट्रमिदम्। अत्र विविधपन्थावलम्बिनः जनाः वसन्ति। तर्हि स्वेच्छया ते अ, कस्यापि मार्गस्य अनुसरणं कर्तुं शक्नुवन्ति। एतस्य कृते धर्मशब्दस्य अनुप्रयोगः वस्तुतः क्रियते। धर्मशब्दस्य अर्थः तु पृथक्। धारणात् धर्मः इत्युक्ते कार्यव्यवहारेण आचरणात् धर्मः, अतः धर्मशब्दस्य अंशः अत्र समागच्छति। प्रायशः धर्मत्वेन अद्यत्वे हिन्दू, मुस्लिम, बौद्ध, जैन, ईसाई इत्यादयः सन्ति। अत एव यत्किमपि स्यात् एतस्यापि अधिकारः सम्प्राप्तः वर्तते मानवाधिकारेषु। अर्थात् मानवाधिकारस्य इदमपि महत्त्वपूर्णम् अंशं वर्तते, महत्त्वं वर्तते यत् अत्र सर्वेभ्यः स्वेच्छया धर्मानुचरणस्य अधिकारः सम्प्राप्तः वर्तते। पुनः स्वेच्छया व्यवसायस्य अधिकारः सम्प्राप्तः वर्तते। वयं यत्किमपि वाञ्छामः, यत्र अस्माकं रुचिः, अवधानं, यत्र अस्माकं कुशलता वर्तते, तेषु क्षेत्रेषु व्यवसायस्य कृते अधिकारः सर्वेभ्यः सम्प्राप्तः वर्तते। यथेच्छया स्वेच्छया कश्चनपि मानवः कस्मिंश्चिदपि क्षेत्रे व्यवसायं कर्तुं शक्नोति। तत्र सर्वकारस्य, समाजस्य, जातिवर्गस्य वस्तुतः प्रतिबन्धः न भवति। अर्थात् मानवाधिकाराणामेव इदं महत्त्वं यत् स्वेच्छया स्वस्य व्यवसायस्य चयनं कश्चनपि मानवः कर्तुं शक्नोति। पुनः यथेच्छया सेवायाः अधिकारः। वस्तुतः यथेच्छया सेवात्यागस्य अधिकारः अत्र भवेत् चेत् उत्तमम्। यथेच्छया सेवायाः अधिकारः इदमपि समीचीनं। यथेच्छया इत्युक्ते यत्र अस्माकम् अभिरुचिः वर्तते, यत्र अस्माकम् अभिमतं वर्तते, यत्र अस्माकं मनः वर्तते, तस्मिन् क्षेत्रे एव कार्यस्य सेवायाः अधिकारस्य सर्वेभ्यः मानवेभ्यः सम्प्राप्तः वर्तते। यत्र अवधानं नास्ति, यत्र अभिरुचिः नास्ति, यत्र अस्माकं मनः न लगति, तस्मिन् क्षेत्रे कार्यस्य अधिकारः नास्ति। स्वेच्छया कश्चनपि मानवः कस्मिंश्चिदपि अभिकरणे विनियुक्तः भवेत्, सः सेवां त्यक्तुं शक्नोति कदापि, यदि तस्य अधिकाराणां तत्र रक्षणं न भवति। तस्य यत्र अस्मिता वर्तते, तस्य अस्मितायाः रक्षणं न भवति। तस्य यद् स्वाभिमानं वर्तते, तस्य संरक्षणं न भवति चेत् सेवां परित्यक्तुम् अधिकारः तस्मै सम्प्राप्तः वर्तते। इत्थं वयं पश्यामः यदि मूलरूपेण चेत् मानवाधिकाराणाम् इदमेव महत्त्वं यत् मानवेभ्यः सर्वासु अपि परिस्थितिषु मानवतायाः संरक्षणार्थम् एते मानवाधिकाराः किं योग्यं निर्मान्ति। अर्थात् मानवीयतायाः संरक्षणं यथा भवेत् तथा सर्वेपि अधिकाराः मानवाधिकारेभ्यः एव सर्वेभ्यः मानवेभ्यः सम्प्राप्ताः सन्ति। फलतः मानवाधिकाराणां परिचर्चा सन्दर्भे यदि मानवाधिकाराणां महत्त्वस्य परिचर्चा न भवेत् चेत् मानवाधिकारशिक्षायाः कदाचित् पूर्णता एव न भवेत्। मानवाधिकाराणां महत्त्वं ज्ञात्वा एव कश्चनपि मानवः आत्मनः संरक्षणार्थं, आत्मनः कार्यक्षेत्रस्य संरक्षणार्थम्, आत्मनः व्यवहारस्य संरक्षणार्थम्, आत्मनः व्यवसायस्य संरक्षणार्थम्, आत्मनः समाजस्य संरक्षणार्थम्, आत्मनः सामाजिकसन्दर्भानां, नियमानां, संस्कृतीनां, सभ्यतानां च संरक्षणार्थं सः कार्यं कर्तुं शक्नोति, निर्णयं स्वीकर्तुं शक्नोति, पुनः संरक्षणमपि एतेषां कर्तुं प्रभवति। अतः मानवाधिकाराणां महती आवश्यकता, महत् महत्त्वं च वर्तते। अग्रे सर्वेपि अध्येतारः सूच्यन्ते यत् भवन्तः गृहे उपविश्य किञ्चित् कार्यमपि कुर्वन्तु। अधुना भवद्भिः अन्वेषणीयं यत् किं भारतीयसंविधानेन मानवाधिकाराणां या परिचर्चा कृता वर्तते
तत्तु वस्तुतः आङ्ग्लशासकानां यदा शासनं समाप्तं तदा संविधाने द्रक्ष्यते, संविधाने उल्लिखितं वर्तते। किं ततः पूर्वमपि भारतीयपरम्परागतशास्त्रेषु मानवाधिकाराणां परिचर्चा वर्तते किम्? अथवा मानवाधिकाराणां वर्णनं वर्तते चेत् किम्? यदि वर्तते चेत् कुत्र, कस्मिन् सन्दर्भे, कस्मिन् ग्रन्थे, केन, कदा कृतं, तान् सन्दर्भान् यदि श्लोकेषु सन्ति चेत् श्लोकान् भवन्तः एकत्रीकृत्य लिखन्तु। एकपृष्ठात्मकं गृहकार्यं भवद्भिः सम्पादनीयम्। अस्तु, तर्हि अद्यतनकक्षा अत्रैव समाप्यते। भवतां यदि कश्चन प्रश्नः भवति, कापि जिज्ञासा भवति, अथवा कश्चन परामर्शः भवति, भवन्तः पुनः व्याख्यानप्रक्रियायां यदि परिवर्तनं किमपि वाञ्छन्ति चेत् भवन्तः अत्रैव कमेण्ट् मध्ये लिखित्वा सूचयन्तु। यद्यपि अस्माभिः सप्ताहान्ते सप्ताहस्य आसप्ताहं यत् कार्यं कुर्मः तस्य समीक्षणं साक्षात् गूगल् मीट् माध्यमेन करिष्यामि। तथापि अद्यत्वे यदि अस्य व्याख्यानस्य सन्दर्भानुगतं यदि कश्चन प्रश्नः भवति, कापि जिज्ञासा भवति चेत् भवन्तः कमेण्ट् मध्ये लिखित्वा अवश्यमेव सूचयन्तु। अग्रिमकालांशे तद्विषये मया चर्चा विधास्यते, ततः अग्रे च अग्रे गमिष्यामः। अधुना एतस्य व्याख्यानस्य अत्रैव समाप्तिं कुर्मः। अस्तु, धन्यवादः सर्वेभ्यः।